नृणां नृणामिति रूपद्वयं साध्यं नृच इति सूत्रञ्च आरब्धम् एवं खलु। नामी इत्यस्य विकल्पः एतेन विधीयते। तत्र छन्दस्युभयथा इति सूत्रात् उभयथा इत्यनुवर्तते। नृच इत्यत्र उभयथा इत्यनुवृत्या रूपद्वयं सिद्ध्यति इत्याशयः। तत्र केचित् छन्दसि इत्यस्यापि अनुवृत्तिमिच्छन्ति नृच इत्येतत् सूत्रे। तथा सति छन्दस्युभयथा इति सूत्रेण तत्कार्यं कृतमिति कृत्वा नृच इति सूत्रस्य वैयर्थ्यप्रसङ्गः। अतः छन्दसि इत्यस्य अनुवृत्तिर्नास्ति, केवलम् उभयथा इत्येव अनुवर्तते इति प्रकृते वक्तव्यः विषयः। इह छन्दस्युभयथा इति सूत्रात् उभयथा इत्यनुवर्तते। छन्दसि इति तु निवृत्तं, तेन चिन्तार्जररेतसां बतनृणां का नाम शान्ते कथा इत्यत्र नृणाम् इति ह्रस्वऋकारान्तस्य अनन्तरं नृणामेको गम्यस्त्वमसि इत्यादि प्रयोगाः संगच्छन्ते। अयं लौकिकः प्रयोगः प्रदर्श्यमानः। यदि छन्दसि इत्यस्य अनुवृत्तिः स्यात् तर्हि लौकिके प्रयोगे ह्रस्वघटितस्य रूपस्य प्रयोग अनापत्तिः। केचित्तु छन्दसि इत्यनुवर्तयन्ति, तत् अयुक्तम्। पूर्वसूत्रेणैव सिद्धे नृच इति सूत्रस्य वैयर्थ्यापत्तेः। छन्दस्सुभयथा इत्यस्ति। छन्दसि यत्र यत्र ह्रस्वघटितं रूपम् अपेक्षितं तत्र सर्वत्रापि एतेनैव सूत्रेण तत्साध्यम् इति इयता एव सिद्धे पुनः नृच इति सूत्रस्य आरम्भः एव व्यर्थः भवति। अतः नृच इति सूत्रारम्भात् एव इदम् अवगम्यते एतत् छन्दोमात्रविषयं न इति। अतः अत्र छन्दसि इत्यस्य अनुवृत्तिः उभयथा इति मात्रस्य एव अनुवृत्तिः विवक्षिता। यद्यपि पूर्वसूत्रे तिसृचतसृ इति अनुवर्तयन्ति, यदपि पूर्वसूत्रे छन्दस्युभयथा इत्यत्र तिसृचतसृ इत्यनुवर्तयन्ति, तदपि अयुक्तं। कुतः? अविशेषेण विकल्पदर्शनात्। तथा च धाता धातॄणाम् इति मन्त्रे तैत्तिरीयैः ह्रस्वः पठ्यते, बह्वृचैस्तु दीर्घः इति दिक्। किं वक्तुमिच्छति? छन्दस्युभयथा इति सूत्रे अस्य विवक्षा का अस्ति? इदानीं नृच इत्यत्रापि छन्दस्युभयथा इति पूर्णं सूत्रम् अनुवर्तते इति व्याख्यातं। तर्हि पूर्वसूत्रस्य वैयर्थ्यं प्राप्तम्। अतः सः किं वदति? न तिसृचतसृ इत्यतः तिसृचतसृ इत्यस्य अनुवृत्तिमिच्छति। तथा च सूत्रार्थः कः लब्धः? छन्दसि तिसृचतस्रोः उभयथा इति लब्धः। तथा च छन्दसि कस्यैव विकल्पः? तिसृचतस्रोरेव विकल्पः। तर्हि धाता धातॄणाम् इति अयं प्रयोगः सिद्धो न भवति। धाता धातॄणां भुवनस्य यत्पतिर् इति कश्चन मन्त्रभागः, तस्मिन् ह्रस्वघटितस्य प्रयोगस्य अनापत्तिरूपदोषः। अतः छन्दस्युभयथा इति सूत्रं विशेषप्रातिपदिकम् अनुपादाय एव पठनीयम्। यदा विशेषप्रातिपदिकम् अगृहीत्वा एव सूत्रं पठ्यते, उत्सर्गशास्त्रवत् सामान्यं पठ्यते, तर्हि नृणाम् इत्यत्रापि तत्साधकं भवति स्म, छन्दस्येव यदि अपेक्षा। अतः नृच इति सूत्रारम्भात् ज्ञापकात् इह छन्दसि इत्यस्य असम्बन्धः केवलम् उभयथा इत्यस्य सम्बन्धः इत्यवगम्यते इति अस्य सूत्रस्य विषयः। अग्रे अनयोरेव इति वक्तुं न शक्यते, लोकेऽपि तदपेक्षा अस्ति। किञ्च
वयं तु शास्त्रैकचक्षुष्काः इति कृत्वा अस्मद्दृष्ट्या अस्तु तिसृचतसृ एतद्विषये एव छन्दसि लोके तु तिसॄणामित्येव रूपम् इति अपि स्वीकुर्मश्चेदपि पुनः क्लेशः। धातॄणामिति रूपं कथं साध्यं? तत् वैदिकं सिद्धं तु तद्रूपं यथा लक्षणम् अप्रयुक्ते इति भवति छन्दसि दृष्टानुविधिः। तत् साध्यं चेत् छन्दस्युभयथा इत्यत्र तिसृचतस्रोरनुवृत्तिः दुष्टा भवति। छन्दस्युभयथा सकलानां दीर्घ सकलानाम् इत्युक्ते मदिष्टानां न छन्दसि प्रयुक्तानाम् अस्ति चेत् दीर्घः दीर्घः ह्रस्वे सति ह्रस्वः। नृशब्दस्यैव लौकिकानाम् इति नास्ति, नृशब्दस्यैव नृणां नृणाम् इत्येतदेव साध्यम्। ततः अग्रे गोतोणित्। गोतोणित् इत्यत्र गकारोच्चारणस्य अनपेक्षा दीक्षितेन्द्रेण मूले एव स्पष्टीकृता। एवं किं विधत्ते गोतोणित् इति? निद्वद्भावमतिदिशति, सर्वनामस्थानस्य निद्वद्भावः। तर्हि गो इत्यङ्गात् परं सर्वनामस्थानं निद्वत् स्यात्। तर्हि अत्र गोशब्दः एव विवक्षितः वा अथवा ओकारमात्रं विवक्षितम् इति विचारे प्राप्ते ओकारमात्रं विवक्षितम् इत्यर्थः उल्लिखितः। तथा च गोतोणित् इत्यस्य स्थाने ओतोणित् इत्येव सूत्रं कर्तुं शक्यम्। किं प्रयोजनं? द्यो शब्दः अस्ति, तस्यापि द्यौः द्यावौ द्यावः इति रूपं भवति इति प्रयोजनम्। तर्हि गकारोच्चारणस्य अपेक्षा अस्ति न वा इत्येव इतोपि विचारः अत्र क्रियते। औतोंशसोः इति किञ्चित् सूत्रमस्ति। ततः अग्रे गाम् इति रूपसिद्ध्यर्थं गोतोणित् इत्यपि सूत्रमस्ति। अनयोः सूत्रयोर्मध्ये द्वितीयैकवचने कस्य प्रवृत्तिः? औतोंशसोः। तर्हि आ ओतः इति छेदः किं करोति? ओकारस्य विषये कार्यं साधयति। यदि अस्मिन् सूत्रे गोतोणित् इति अस्मिन् सूत्रे गकारः विवक्षितः तर्हि औतोंशसोः इति सूत्रम् अन्यत्र चरितार्थं भवितुमर्हति गोशब्दं त्यक्त्वा। गोशब्दं त्यक्त्वा अन्यत्र क्वचित् ओकारान्ते किं चरितार्थम्? औतोंशसोः इति सूत्रं चरितार्थम्। तर्हि तस्य गोतोणित् इत्येतत् सूत्रबाधकत्वं भवितुं नार्हति। यतोहि इदं प्रतिपदविधानं। गकारस्य उच्चारणमस्ति चेत् सर्वनामस्थानोद्देश्यत्वेन निद्वद्भावविधानं प्रतिपदविधानं भविष्यति। अतः तद्बाधकत्वं सामान्यशास्त्रस्य न स्यात् औतोंशसोः इत्यस्य। यतः अत्र सूत्रे गकारः नापेक्षितः, ओतोणित् इत्येव सूत्रं, तदानीम् इदं सूत्रं सर्वत्र व्याप्नोति। सर्वः ओकारः अस्य विषयः भवति। यदा सर्वः ओकारः अस्य विषयः तदानीम् ओतोणित् इत्येतत् कर्तृक अवश्यप्राप्तौ आरम्भः भवति औतोंशसोः इत्यर्थः। तदानीम् अपवादत्वं सम्भवति। अन्यथा अपवादत्वाभावेन गाम् इति रूपसाधकत्वम् अस्य सूत्रस्य न स्यात् इत्यपि क्लेशः। तदेव विचार्यते। ओतोणिदिति वाच्यं गोतः इत्यपहाय ओत इति वाच्यमित्यर्थः। तथा च गामित्यत्र परत्वात् वृद्धौ सत्याम् आत्वं न स्यादित्याशङ्क्य। एवं खलु? गोतोणित् इत्येव यदि आदौ प्रवर्तते तर्हि औकारः जातः। अत्र तु तपरकरणमप्यस्ति। औतोंशसोः आ ओतः, तस्मात् किञ्चिद् विकारे अत्र आकारस्य प्रवृत्तिः भवितुं नार्हति। अतः अप्राप्तिमाशङ्क्य परत्वाद् वृद्धौ सत्याम्
आत्वं न स्यात् इत्याशंक्य निरवकाशतया आत्वेन वृद्धिः बाध्यते इति औतोंशसोः इति सूत्रे भाष्यकृता उक्तम्। पंक्त्यर्थः अवगम्यते। इदानीं यद्यादौ परत्वात् वृद्धिः स्यात् तर्हि ओकारः न लभ्यते। ओकारस्य अनुपलब्धत्वे आकारः भवितुं नार्हति इति शङ्कां कृत्वा उत्तरं भाष्यकारेण किं कृतम्? आत्वविधानं निद्वद्भावस्य बाधकम् इत्युक्तम्। कथं बाधकम्? निरवकाशत्वात् बाधकम्। औतोंशसोः गाम् इति रूपं खलु साध्यम्। औतोंशसोः इत्यनेन न खलु आ ओतः इत्येव छेदः इत्येव मूले अस्ति। आ ओतः आकारः विधीयते, ओकारस्य आकारः विधीयते। एवं वा? तथा च निरवकाशत्वात् बाधकत्वं भाष्यकारेण निर्णीतम्। निरवकाशत्वं तदा भवति यदा गोतोणिति सूत्रं सकल ओकार विषये प्राप्नोति। अन्यथा निरवकाशत्वं न स्यात्। गोशब्द विषये गोतोणित्, अन्यत्र औतोंशसोः इति कृत्वा ओतः इति सूत्रे पाठ्यं। गोतः इति ओकारोपलक्षणतया वा व्याख्येयम् इति। एकं वा उपलक्षणत्वम् अथवा गकारः न पाठ्यः। कृतसूत्रस्य व्यवस्था का? उपलक्षणत्वेन व्यवस्था। वृत्त्यादिग्रन्थेष्वपि उपलक्षणतया इत्युक्ते स्वबोधकत्वं नास्ति, स्व इतरमात्रबोधकत्वम् अत्र गोशब्दस्य ओकारान्तबोधकत्वम्। वृत्त्यादिग्रन्थेष्वपि एवमेव स्थितम् इति। तस्मात् अपवादत्वसम्पत्तये भाष्यकारस्य निरवकाशतया बाधकत्वसम्पादनार्थं तस्य सिद्ध्यर्थं किं करणीयं भवति? गकारस्य उच्चारणार्थत्वम् अर्थात् अत्र केवलं व्यपदेशार्थत्वेन उपादानं कृतमस्ति इत्येव स्वीकारः कर्तव्यः। अग्रे इत्योकारोपलक्षणतया इत्यस्ति। तपरकरणेन अग्रे किमस्ति पुस्तके? तपरकरणेन गस्य अविवक्षितत्वलाभादिति भावः। सत्यं। गोतोणिति इति सूत्रमस्ति। गोः इति वक्तुं शक्यते। गोतः इति किमर्थम्? गोः इति वक्तव्ये तपरकरणं व्यर्थं। तपरकरणं क्व क्रियते? वर्णनिर्देशे क्रियते। तपरस्तत्कालस्य इति आनुपूर्वीग्रहणार्थं न भवति, वर्णनिर्देशे भवति। अतः तपरकरणमपि कृतमस्ति। तदपि गमकम्। अत्र गकारः उपलक्षणतया अस्ति, न विवक्षितः इति। पूर्वं तथा दृष्टं गोतोणितु इति। उपरञ्जकतया उपलक्षणतया इत्येव योजनीयम्। प्रसिद्धोऽयं शब्दः इति कृत्वा तथा उच्चारणं कृतमिति भगवतः पाणिनेः विषये व्याख्ये। अग्रे स्मृतौः इति। स्मृतः निरवकाशत्वञ्च इति तु अग्रे अस्ति। इतोपि वक्तव्यमस्ति। गोतोणिति इति विषये एतावता न समाप्तं। तद्यौशब्दे एव चरितार्थं भवतु इति काचित् शङ्का अस्ति। तत्र अस्ति पुनः निरवकाशः। स्मृतौः इति। स्मृतः उः येन सह स्मृतो इति ओकारान्तः सम्पादितः दीक्षितेन्द्रेण। तस्य स्मृतो शब्दस्य पुनः एवमेव गोतोणित् इत्यनेन निद्वद्भावादिकं योज्यं। स्मृतौः इति अतः रूपं। यत्त्वाहुः गोशब्देन औणादिकेन किमर्थं गकारः इति तत्र योजनं कर्तुं काचित् प्रवृत्तिः। गोशब्दसहितः यः ओकारस्य पाठः, गकारविशिष्ट ओकारपाठस्य औणादिकशब्दस्यैव अयं
इत्येतत् ज्ञापनार्थत्वं भवतु तेन द्यौ शब्दे एव प्रवृत्तिः इति स्वीकुर्मः। गोतोणिति सूत्रकारेण सूत्रं तु कृतं, तस्य किञ्चित्तु फलं वक्तव्यम् इति विचिन्त्य सः चिन्तयति ओतोणित् इत्युच्यमाने सर्वस्मिन् ओकारे प्रवृत्तिः स्यात्, गोतोणित् इति कथनात् औणादिक अव्युत्पन्न ओकारान्तानामेव इदं कार्यम् इति फलं किञ्चित् दर्शयामः। यथा गोशब्दः अव्युत्पन्नः तथा द्यो शब्दः अव्युत्पन्नः, तस्मिन् अयं प्रवर्तते, अन्यत्र न प्रवर्तते इत्येवम् अर्थात् अन्यत्र इत्युक्ते यः व्युत्पन्नः वा स्यात् अन्यथा सिद्धः, औणादिको न भवति, तत्र इदं सूत्रं न प्रवर्तते इति व्याख्यास्यामः इति यदि उच्यते तर्हि पुनः भाष्यविरोधः। भाष्ये किं कृतं? निरवकाशत्वादिति पदमस्ति। इदानीं द्यौ शब्दे गोशब्दे च गोतोणित् इति सूत्रं प्रवर्तते, स्मृतो इत्यत्र औतोंशसोः इति सूत्रं प्रवर्तते, यत्र गोतोणित् इति सूत्रं न प्रवर्तते। तर्हि गोतोणित् इत्येतत् सूत्र अप्राप्तियोग्ये स्मृतो अम् इत्यवस्थायाम् औतोंशसोः इति सूत्रं चरितार्थम्। तर्हि यदि अन्यत्र अप्राप्तियोग्ये चारितार्थ्यमस्ति तर्हि कथं निरवकाशत्वादिति वदति भाष्यकारः? तद्विरोधो भवति। अतः अत्र गकारग्रहणं किम् औणादिक ओकारान्तस्य एतत् कार्यार्थम् इति व्याख्यानमपि दुष्टम् इति योजितवान्। तदेव यत्त्वाहुः गोशब्देन औणादिकेन सादृश्यात् द्योशब्द एव लक्ष्यते न तु ओकारान्तमात्रम्, तेन स्मृतोः स्मृतवौ स्मृतवः इत्येव भवतीति। स्मृतावौ इति न भवति, स्मृतौः इत्यपि न भवति, तत्र निद्वद्भावो नास्ति इति न भवति इति तद्भाष्यविरुद्धम्। कथं? गोद्योभ्यामेव परस्य नित्वाभ्युपगमे हि, एवं खलु, गोद्यो एतयोरेव गोतोणित् इत्यस्य प्रवृत्तिः, तयोरेव परस्य सर्वनामस्थानस्य निद्वद्भावः, नित्वाभ्युपगमे हि औतोंशसोः इत्यात्वस्य स्मृतां किं स्मृताम् इत्यादिः अवकाशः स्यात्, एवं खलु। स्मृतो इति शब्दे अं प्रत्यये औतोंशसोः इति सूत्रं चरितात्, अवकाशः स्यात्। तथा च गामित्यत्र परत्वात् वृद्धेः दुर्वारतया आदौ वृद्धिः कृता, तर्हि गौ अम् इत्येव अस्ति इदानीं, तथा च गावमित्येव रूपं स्यात्, गाम् इति भवितुं नार्हति, अग्रेपि तपरकरणमस्ति इति कृत्वा वृद्धेः दुर्वारतया उदाहृतभाष्योक्तम् आत्वस्य बाधकत्वं निरवकाशत्वञ्च न संगच्छते इति दिक्, एवं खलु। यदा सावकाशः तदा अपवादत्वं नास्ति, अपवादत्वाभावे निरवकाशत्वेन बाधकत्वं भवितुं नार्हति। विप्रतिषेधः आगतः, विप्रतिषेधे तु परेण कार्येण भवितव्यं। किञ्च भाष्यकारः अत्र पुनः पूर्वविप्रतिषेधविषये चर्चामपि न कृतवान्। निरवकाशत्वञ्च इति चो हेतौ यतः निरवकाशः अतः बाधकत्वम्, एवं खलु। यतः अयं निरवकाशः अतः बाधते इत्युक्तम्। इदानीं भवदुक्तप्रकारे तु निरवकाशत्वं नष्टं, बाधकत्वमपि नश्यति। तदेव तत्कार्यं तु न इष्टं, तदपि कार्यं तु भविष्यति इत्युक्ते तत्कार्यमेव न इष्टं। भवति चेत् इष्टं रूपं न सिद्ध्यति खलु। औत्वं भवति चेत् आत्वं पुनर्भवितुमेव नार्हति। यतः निरवकाशत्वम् अतः बाधकत्वम् इत्युक्तं न संगच्छते इत्यर्थः। भाष्यविरोधः इत्याशयः उक्तः। ततः तथा सति औकारान्ते दोषः। त्रीणि यथा भवता उक्तं तथा औकारेण
विग्रहे कृते अपि गोशब्दे इष्टं सिद्ध्यति। ओकारस्य पृथक् प्रश्लेषस्य अपेक्षा नास्ति। परत्वादादौ वृद्धिः कृता ततः परम् औतंशसोः इति प्रवर्तते। अस्तु भवतु, परन्तु यत्र नेष्टम् औकारान्ते तत्रापि प्रवृत्तिर्भवति इति खलु दोषः। तदा पुनः व्याख्येयम् ओकारान्तः यः औकारान्ततां प्राप्नोति तस्यैव इदमिति। तदा एतत् सर्वं कुतः? योग्यं गकारः उपलक्षणतया व्याख्येयः। ततः अग्रे रायो हलि किं क्रियते? रायो हलि इत्यनेन रयि शब्दस्य आकारः अन्तादेशः स्यात् हलादौ हलि परे, हलादौ विभक्तौ रायो हलि। तर्हि कानि रूपाणि? राहरायौ रायः। प्रथमैकवचनेपि आत्वं भवति न भवति? भवति। राह किं प्रथमैकवचने? तस्य कश्चन सन्देहः अस्ति। प्रथमैकवचने का विभक्तिः? जस् प्रथमैकवचने भोः प्रसिद्धा विभक्तिः। तद्धितश्च सर्वविभक्तिः इत्यत्रापि प्रसिद्धा विभक्तिः एषा। तत्रापि भवति एषा विभक्तिः, अव्ययेष्वपि भवति। अस्तु, अग्रे अर्थरे विभवा अपि इत्यमरात् पुंस्त्वं सम्राया भूयसा सृजा इत्यादि प्रयोगाच्च रायिश्छान्दसः इति भाष्यं। तच्च क्यजन्तस्य रयिशब्दस्य छान्दसत्वपरं न तु केवलस्यापि इति वान्तोयि इति सूत्रे कैयटः। केवलोऽपि छान्दसः इति पक्षान्तरं स एवाह। अर्थात् इदानीं रयिशब्दस्तु पठ्यते अत्र। अस्य रयिशब्दस्य इह पाठे किं कारणम् इति प्रश्नः। यतोहि दर्श्यमानाः सर्वे छान्दसः प्रयोगाः। तर्हि अस्माकं वैदिकप्रकरणे यत्र अस्माकं प्रवृत्तिरेव नास्ति, अपठिते भागे एव खलु एकं सूत्रम् इदानीं न्यूनं भवति अस्मिन् प्रकरणे इति तस्य शङ्का नास्ति। यः अत्र प्रयुज्यमानः शब्दः सः क्यजन्तः, तस्य छान्दसत्वम् इति कैयटः अभिप्रेतवान्। अतः केवलरयिशब्दस्य लोके प्रयोगो अस्ति इति एकदा उक्तं। कदाचित् किम् अयमपि छान्दसः इति स एव कैयटः अपि अभिप्रेतवान्, कथञ्चित् अस्य प्रयोगस्तु अस्ति इति मत्वा किं कृतम्, अस्य शासनम् अत्रैव दर्शितम् इति। अमरात् पुंस्त्वम् इति कथम् अर्थरे विभवा अपि इति अस्ति। पूर्वं यथा उक्तं तद्वदत्रापि अन्वयः। पूर्वं पुंस्त्वं कथं निर्णीतम् अस्माभिः? वर्षाभूशब्दे द्वन्द्वनिर्देशात् पुंस्त्वम् इत्युक्तम्। अत्रापि तदेव। भिन्नलिङ्गानां न द्वन्द्वः इति तेन परिभाषणात् इति भावः। अतः समानलिङ्गत्वं भवेत्। नृशब्दः अत्र योजितः, अर्थशब्दस्तु पुंसि अस्ति, तर्हि तदग्रे रयिशब्दः पुंसि एव भवेत्। अतः अस्य पुंस्त्वं सिद्धम् इति वदति। भाष्यमिति स्थानेन्तरतमसूत्रे इति भावः। क्यजन्तस्येति राह रयिशब्दो यि प्रत्ययान्तश्छान्दसः इति भाष्याक्षरार्थः। रायि छान्दसः इत्यस्ति खलु। रायि छान्दसः अर्थात् अयं रयिशब्दः यकारादिप्रत्ययान्तः इत्यस्य कः अर्थः? क्यजन्तः इत्यर्थः लब्धः। स एव छान्दसः केवलस्तु लोकेऽपि प्रयोक्तुं शक्यः। अतः कैयटः तथा व्याख्यानं कृतवान्। अतः किमुक्तं? राह रयिशब्दो यि
यकारादि प्रत्ययान्तश्छान्दसः इति भाष्य अक्षरार्थः। यकारेण यकारादिः प्रत्ययो लक्ष्यते। अनन्तरम् इकार उच्चारणार्थः प्रायेण विसर्गरहितः एव पाठः। अत्र मूले रायिः छान्दसः इति लिखितमस्ति। अत्र विसर्गरहितः एव पाठः योग्यः इति शब्दरत्नकृत् अभिप्रेति। अन्यथा यिः इत्यस्य व्यपदेशः कष्टाय भवति। रायिः इत्यत्र इकारः उच्चारणार्थः इत्युक्तं यिमात्रं विवक्षितमित्याशयेन। यदि विसर्गोऽप्यवशिष्यते तस्यापि पुनः का कथा इति वक्तव्यं भवति। अतः इकार रहित प्रायेण विसर्गरहितः एव पाठः। तदा यादौ प्रत्यये इत्यर्थः इति भावः। यकारादौ प्रत्यये परे अर्थात यकारादिः यः प्रत्ययः रैशब्दात् भवति तद्रूपस्य यदि प्रयोगः तर्हि छन्दस्यैव केवलस्य लोके। अतएव रायमिच्छतीति विग्रह प्रदर्शन परभाष्यं संगच्छते। यतः त्यजन्तस्यैव अत्र विवक्षा। अतः रायमिच्छति इत्यस्मिन्नर्थे रैशब्दोत्पादनं तत्र संगच्छते। नहि किमस्ति नहि विग्रहश्छन्दः अतएव रायि आशा रय्याशा इति अचः परस्मिन्नित्यत्र भाष्ये प्रयुक्तमिति भावः। रायि अर्थात लौकिकः प्रयोगः प्रदर्शितः। रायि आशा रय्याशा। अत्र रय्याशा इति करणसन्दर्भे रायि आशा इति विग्रहो दर्शितः। अस्य कः आशयो नास्ति? यकारान्ति प्रत्ययः इत्यादि आशयः नास्ति। इदं तु शब्दविग्रहप्रदर्शनपरं वाक्यं भाष्यकारस्य। यदि रैशब्दस्य लोके प्रयोगः एव न स्यात् तर्हि रायि आशा रय्याशा इति कथं वा प्रयोगं कुर्यात् भाष्यकारः? यत् रय्याशा इति पदं वेदे स्यात् कदाचित्, परन्तु रायि आशा रय्याशा इति कथनं तावत् एतद् वैदिकदर्शनार्थं नास्ति, लौकिकव्यपदेशार्थमेव इदं पदमत्र प्रयुक्तम् इति। अचः परस्मिन्नित्यत्र भाष्ये प्रयुक्तमिति भावः। अग्रे ग्लौर्मृगाङ्कः कलानिधिः इत्यमरः एवं जनानवतीति जनौः ज्वरत्वर इति ऊठ् एत्येधत् इति वृद्धिः जनावौ जनावः इत्यादि। अवरक्षणेति जनान् अवति अव इत्यस्य ऊठि कृते ऊ इत्येव निष्पन्नम् एवं खलु। ततः वृद्धौ जनौ इति रूपं सिद्ध्यति। जनौ इत्यस्य रूपं दर्शितम् औकारान्तः। यदि भवदुक्तप्रकारेण औतोंशसोः इति छेदे औकारः प्रश्लिष्टः अत्रापि जनाम् इति रूपं स्यात्, जनावम् इति रूपं न स्यात् इति दोषः। अतः औतोंशसोः इत्यत्र ओतः इत्येव छेदः कार्यः। मूले पक्षान्तरमिति अत्र अस्ति। इत्येतावता निर्दिष्टः भागः अत्र पूर्णः। इत्यजन्ताः पुल्लिङ्गाः मदर्थम् अयं भागः निर्दिष्टः ज्येष्ठैः तदत्र सङ्गतं। किमपि प्रष्टव्यं चेत् पृच्छन्तु, अन्यथा ङिति ह्रस्वश्च इत्यस्य एकस्य सूत्रस्य विचारं वक्ष्यामि। भाष्यकृता किम् उक्तं? निरवकाशत्वात् आत्वं निद्वद्भावं बाधते इत्युक्तम्। सत्यं वा? किमुक्तं? निद्वद्भावं बाधते। यदि गोतोणिति इति सूत्रे गकारः विवक्षितः तर्हि अन्यस्मिन् लक्ष्ये औतोंशसोः इति सूत्रं चरितार्थं। चरितार्थं चेत् निरवकाशत्वादिति वक्तुं शक्यते वा? न शक्यते। परन्तु भाष्यकारः किं वदति? बाधते इति वदति। तस्मात् अत्र गकारः न विवक्षितः इति।
ङितिः ह्रस्वश्च किं वक्ति सूत्रम्? बुद्धिपरिकल्पितम् अपादानत्वं नेह विवक्षितम् इति वा? हा, भित्रार्थानां भयहेतुः इति सूत्रम् अर्थात् भाष्यकारेण अपादानसंज्ञा प्रकरणे सर्वाणि सूत्राणि त्यक्तानि। ध्रुवोपाये अपादानमिति सूत्रेणैव सिद्धिर्भवति इति विचिन्त्य, तर्हि ध्रुवोपाये अपादानम् इति सूत्रं तु विश्लेषे सत्येव अवधेः अपादानसंज्ञां करोति। तर्हि प्रकृते वृश्चिकात् भीः वृश्चिकात् बिभेति इत्येतत् प्रयोगे वृश्चिकस्य कस्मिन् विश्लेषे अवधित्वं? कस्मिन् विश्लेषे? विश्लेषे साध्ये अवधिभूतस्य खलु अपादानसंज्ञा। तर्हि अत्र कः विश्लेषः यत्र वृश्चिकः अवधिर्भवति इति प्रश्नः प्राप्तः। तदा भाष्यकारेण बुद्धिकृतः अत्र विश्लेषः। बुद्धिकृतः नाम आदौ बुद्ध्या वृश्चिकं स्पृशति, ततः बुद्धिः प्रतिनिवर्तते। प्रतिनिवृत्तिसन्दर्भे कस्मात् प्रतिनिवर्तते? यथा पाटलिपुत्रकात् प्रत्यागच्छति तद्वत् बुद्धिः वृश्चिकात् प्रत्यागच्छति। तस्मादत्र अवधिर्भवति वृश्चिकः, अतः अपादानसंज्ञा भवति इत्येवं स्वीकृत्य सर्वाण्यपि सूत्राणि एवमेव प्रत्याख्यातानि। बुद्धिः गत्वा स्पृशति, बुद्धिः प्रत्यागच्छति। तर्हि प्रत्यागमनक्रियायां बुद्धेरवधित्वं भवति इत्युक्तम्। इत्येवं रूपेण प्रत्याख्यानं कृतं भीत्रार्थानां भयहेतुः इति। तथा च तत्र षष्ठी प्राप्ता इति पूर्वपक्षिणः आशङ्का। पञ्चमी तु अत्र इदानीं भाष्यकारेण तु साधिता, अपादाने पञ्चमी तु साधिता। तर्हि अपादानत्वात् पञ्चमी अस्ति चेत् इदानीं किं प्राप्तुम्? उभयथापि अपादानसंज्ञा एव। पञ्चमी तु केनापि न विधीयते। भित्रार्थानां भयहेतुः इत्यपि अपादानसंज्ञा, ध्रुवोपाये अपादानमित्यपि अपादानसंज्ञा एव। तर्हि अपादानत्वमेव प्राप्तम्। अपादानत्वे प्राप्ते कारकपूर्वत्वात् तर्हि यणा भवितव्यम् इति प्राप्ते तदानीं षष्ठी इत्युक्तम्। षष्ठ्या समासश्चेत् तदानीं सम्बन्धमात्रे एषा षष्ठी भवति इति कृत्वा दोषो नास्ति इति पृष्टे तत्र पूर्वपक्षिणः एषा शङ्का अस्ति। भित्रार्थानां भयहेतुः इति सूत्रं षष्ठ्याः अपवादात्वेन आरब्धम् इति। अपादानसंज्ञार्थं नारब्धं, तत्र षष्ठी प्राप्ता, तदर्थम् आरब्धमिति एकः पक्षः अस्ति। अस्तु, तर्हि तदर्थम् आरब्धं चेत् पुनः अन्यदुत्तरमपि दातव्यं भवति इति कृत्वा मध्यमपदलोपि समासोऽपि दर्शितः। अतः उत्तरद्वयं दत्तम्। अत्र यः आशयः सः बालमनोरमायामेव अस्ति। न विवक्षितम्, अतः षष्ठी भवति इति। अवधित्वविवक्षायां खलु अपादानसंज्ञा कर्तुं शक्या इति निरूपितम्। केवलं यदा कौमुदी पठ्यते तदा सामान्यपाठसन्दर्भे वयं कथं व्याख्यां कुर्मः? षष्ठ्या समासः इति एकदा उक्त्वा ततः परं वृश्चिकसम्बन्धिनी भीः इति वदामः। एतत् श्रुत्वा किं भाति? षष्ठ्यर्थः अत्र सम्बन्धशब्देन उच्यते इति वद् भाति। षष्ठ्यर्थः अत्र वृश्चिकापादानकभीः नास्ति, भयं नास्ति, किन्तु वृश्चिकसम्बद्धं भयं, तत् विवरणवाक्यमिति वद् भाति। परन्तु तद् विवरणवाक्यं नास्ति, तदपि समासान्तरदर्शकं वाक्यं। वृश्चिकस्य भीः इति प्रथमं दर्शितं, द्वितीयेन मध्यमपदलोपि समासः दर्शितः इति तदेव अत्र स्फुटं प्रतीयते। केवलं मूलपठनकाले तद्विवरणवाक्यवत् प्रतीयते। गच्छामः। ङितिः ह्रस्वश्च किं कर्तुमारब्धं सूत्रं? नदीसंज्ञायाः विकल्पेन विधानार्थम् आरब्धं सूत्रम्। कस्मिन् शब्दे? ह्रस्व इकारान्ते, दीर्घ इकारान्ते, ह्रस्व कस्मिन् शब्दे इदम् आरब्धमिति? मतिशब्दे आरब्धम्। एवं वा? मतिशब्दे आरब्धम्। तर्हि मतिशब्दे विकल्पेन ङित्सु नदीसंज्ञायाः विधानार्थम्
एतस्य सूत्रस्य कौमुद्याम् आरम्भः। इतः पूर्वं कानि सूत्राणि अष्टाध्याय्यां यूस्त्र्याख्यो नदी नेयङ्वंस्थानावस्त्री वामी ङितिः ह्रस्वश्च ततः अग्रे शेषो घ्यसति। घिसंज्ञा वर्तते इतः ह्रस्वस्य अनुवृत्तिः। तर्हि पूर्वं कस्य केन सह सम्बन्धः क्लुप्तः इति द्रष्टव्यम्। क्लुप्तः निश्चितः। यूस्त्र्याख्यो नदी इत्यत्र यू इत्यस्य स्त्र्याख्येन सह सम्बन्धः निश्चितः। ततः अग्रिमं सूत्रमस्ति नेयङ्वंस्थानावस्त्री। तर्हि यङ्वंस्थानु ततः अग्रे यू स्त्रीशब्दभेदस्तु अस्माकम् अपेक्षितः नास्ति, सत्यक्तः। यङ्वंस्थानौ यू नित्यस्त्रीलिङ्गौ नदीसंज्ञो नस्तः। अत्र वयं वर्णसंज्ञापक्षे एव चिन्तयामः। तदन्तसंज्ञापक्षः भवति चेदपि क्लेशस्तु नास्ति, सर्वं वारणं शक्यते। भवतु इवर्णस्य संज्ञा इत्येव स्वीकृत्य गच्छामः। तर्हि पूर्वं कथमन्वयः? यस्य ईकारस्य ऊकारस्य च इयङ् स्थानित्वमस्ति तस्य नित्यस्त्रीलिङ्गस्य नदीसंज्ञा न भवति इति पूर्वसूत्रेण निषेधः कृतः। ततः वामी। पूर्वसूत्रे यः सर्वः प्राप्तः तस्य विकल्पः, एवं खलु? तर्हि पूर्वसूत्रे किं प्राप्तं? नदीसंज्ञायाः निषेधः प्राप्तः। तस्य निषेधस्य वामीति विकल्पः, निषेधविकल्पः सम्पन्नः। तथा च विकल्पेन नदीसंज्ञा भवति इति लब्धम्। समानरीत्या अत्रापि तर्हि तदेव खलु वा इति अनुवर्तनीयम्। तदेव वा इति अत्रापि अनुवर्तनीयम्। ङितिः ह्रस्वश्च इति वर्तते। नेयङ्वंस्थानावस्त्री इत्यतः न इति त्यक्त्वा इयङ्वंस्थानावस्त्री इति अनुवर्तनीयम्। तथा च वाक्यद्वयं सम्पादनीयमिति सिद्धान्तः। तद् पश्यामः। शब्दरत्नकारः किमर्थम् एवमेव करणीयम् इति विवृणोति। अत्र अप्राप्तविभाषा व्याख्यायते लाघवात्। लाघवादेशा अप्राप्तविभाषा इत्युच्यते। तर्हि प्रथमं वाक्यं किं क्रियते अस्माभिः? ङिति इत्येतत् संयोज्य यङ्वंस्थानौ अस्त्री इत्येतद् योजयित्वा यू इति च अनुवर्त्य स्त्र्याख्यो नदी इति च सम्बध्य एकं वाक्यं सम्पाद्यते। किं तद्वाक्यं? यङ्वंस्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ यौ ईवर्ण ऊवर्णौ ङिति नदीसंज्ञौ वास्तः इत्येवं व्याख्या। तर्हि अनुवर्तमानस्य सर्वस्यापि प्रथमवाक्ये अन्वयः। अनुवर्तमानस्य सर्वस्यापि किमपि न त्यक्तम् अस्माभिः। यौस्त्र्याख्यो नदी सर्वं यथावत् स्वीकृतं। नेयङ्वंस्थानावस्त्री इत्यत्र न इति त्यक्त्वा अन्यत् सर्वम् अनुवर्तं, तत्सर्वं यथावत् स्वीकृतं। वा इत्यनुवृत्तं यथावत्। ङिति इति इतः सम्बद्धम्। ह्रस्वश्च इति द्वितीयं वाक्यं। तर्हि स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ यङ्वंस्थानौ यौ ईवर्णो वर्णौ तौ ङिति नदीसंज्ञां वा प्राप्नुतः इति व्याख्यातम्। ततः अग्रिमपदमस्ति ह्रस्वश्च। ह्रस्वश्च इत्यस्ति इति कृत्वा यू इत्यस्य यथावत् सम्बन्धः न शक्यः। तस्य केवलं वर्णप्रतिपादकत्वम् इति वक्तव्यम्। तर्हि ह्रस्वौ इवर्णो वर्णौ इति लब्धम्। यूस्त्र्याख्यौ नदी इति सूत्रात् स्त्र्याख्यशब्दे आख्याशब्दं त्यक्त्वा स्त्री इति सम्बध्यते। आख्याशब्दं त्यक्त्वा केवल स्त्री इत्येव सम्बध्यते। तर्हि स्त्रीवाचकौ इत्येव लब्धम्। अतः ह्रस्वौ इवर्णो वर्णौ स्त्रीवाचकौ नदीसंज्ञां वा प्राप्नुतः ङिति इति द्वितीयं वाक्यम्। तर्हि अस्मिन् उभयस्मिन्नपि वाक्ये प्राप्नुतः वा इत्येव अस्माभिः इदानीम् उक्तं। वा प्राप्नुतः इत्येव।
परन्तु पूर्वस्मिन् वाक्ये यथावत् चिन्त्यते चेत् नेगमं स्थानावस्त्री इत्यनेन निषेधः कृतः, स च निषेधः वामी इत्यत्रापि सम्बध्यते इति यदि चिन्त्यते, निषेधे प्राप्ते वामी, तत् समानरीत्या अत्रापि किं कर्तव्यं, निषेधेन सह विकल्पः योजनीयः। तर्हि निषेधेन सह विकल्पः इत्युक्ते निषेधः पूर्वं प्राप्तः, तस्मिन् निषेधे प्राप्ते निषेधस्य अयं विकल्पः। इदानीं किं किं चिन्तनीयं, निषेधे प्राप्ते इति वक्तव्यं चेत् पूर्वं केन प्राप्तमिति चिन्तनीयं। तर्हि प्रथमं प्रापकं विचिन्त्य ततः निषेधं विकल्प्य तस्य निषेधस्य विकल्पः इदानीं साधनीयः इत्येतावत् बृहत् भवति इदं। यदा तु विधिरेव कर्तव्यः तदानीं किं प्राप्तं किं न प्राप्तम् इत्यादिकं न द्रष्टव्यं, साक्षात् विकल्पेन विधेयः। अतः अत्र लाघवं निषेधस्य विकल्पे कथनीये प्राप्तिपूर्वको हि निषेधः इति कृत्वा पूर्वां प्राप्तिं ज्ञात्वा ततः निषेधं च दृष्ट्वा पुनर्विकल्पः कर्तव्यः इति गौरवं। साक्षात् विधिविकल्पश्चेत् इतरस्य अनपेक्षितत्वात् लाघवं भवति। अतः किमुक्तम्, अप्राप्तविभाषा इत्युक्तम्। एतदप्यस्ति ह्रस्वविषये तु प्राप्तविभाषा कथञ्चित् वक्तुमेव न शक्या। पूर्वेषु सूत्रेषु ह्रस्वविषयकचिन्ता न कृता। तर्हि यदि ह्रस्वविषये अप्राप्तविभाषा वक्तुं शक्या, प्राप्तविभाषा च वक्तुं शक्या इति स्थितिः, तथा सति उभयत्र समानरीतिश्चिन्तयितुं शक्या अस्ति। अत्र तु ह्रस्वविषये अप्राप्तविभाषा एव वक्तव्या। अतः किं क्रियते, साजात्यं परिकल्पयितुं लाघवमपि दृष्ट्वा, केवलं साजात्यपरिकल्पनमेव न, लाघवमपि दृष्ट्वा दीर्घविषयेपि अप्राप्तविभाषा इत्येव गृह्यते। तदत्र विवृतम्। तत्र नदीसंज्ञाविषये पक्षद्वयम् एवं खलु। नदीसंज्ञाविषये पक्षद्वयं। कथं पक्षद्वयं, नित्यस्त्रीत्वस्य व्यपदेशभेदेन पक्षद्वयं। कः नित्यस्त्रीलिङ्गः इति पृष्टे पक्षद्वयम् उपस्थितम्। तत्र भाष्यस्य एका पङ्क्तिरस्ति, नित्यस्त्रीलिङ्गौ इत्येवं विध नियमः नाश्रियते। ततः अत्र स्त्रीविषयावेव यौ नित्यम् इति भाष्यस्य पङ्क्तिः। स्त्रीविषयावेव यौ नित्यम्, एतस्य व्याख्यानं हरदत्तेन अन्यथा कृतं, कैयटेन अन्यथा कृतम्। एतद् व्याख्यानभेदेन पक्षद्वयं लब्धम्। भाष्यस्य एकावेव पङ्क्तिः, स्त्रीविषयावेव यौ नित्यम्, अर्थात् यौ इत्यनेन अत्र विवक्षितौ इवर्णो वर्णौ। तर्हि यौ इवर्णो वर्णौ स्त्रीविषयावेव, नित्यं स्त्रीविषयावेव। तत्र एवकारस्य अन्वयस्थानभेदेन, एव इति अव्ययमस्ति। वयं तु वदामः संस्कृतभाषायां वाक्यस्य पदपरिवर्तनेन स्थानपरिवर्तनेन अर्थव्यत्यासः न भवति। किम् उदाहरणं दास्यामः, रामः वनं गच्छति, इदं कारकमस्ति। कारकप्रयोगे, कारकघटितवाक्यप्रयोगे शब्दानां स्थानव्यत्यासेन अर्थव्यत्यासः न भवति, परन्तु अव्ययानां स्थानव्यत्यासेन तु अर्थव्यत्यासः भवति। रामः एव सुन्दरः, रामः सुन्दरः एव, अनयोरर्थव्यत्यासः नास्ति किम्? महान् अर्थव्यत्यासः अस्ति। अतः योऽयम् अस्माकं बुद्धौ आरोपितः, संस्कृतभाषायां पदव्यत्यासेन अर्थव्यत्यासो न भवति पदस्थानव्यत्यासेन इति, सः एकांशविषयः, पूर्णो नास्ति। तद्वदत्र इदानीं स्त्रीविषयावेव यौ नित्यम् इत्यत्र एकः एवकारः अस्ति। तस्य एवकारस्य स्थानव्यत्यासेन अन्वयं कृत्वा
हरदत्तस्य मतं कैयटस्य मतं च भिन्नं भिन्नं जातं। तर्हि तस्य मतस्य विवरणं शब्दरत्नकृत् करोति। मूले तस्य उपादानमस्ति। परममूले कुत्र अस्ति इदं पक्षद्वयम्? हरदत्तस्य कैयटस्य च मतं मूले सिद्धान्तकौमुद्यां क्व लिखितं? वामी इत्यत्र लिखितं। वामी इति सूत्रं कुत्र अस्ति? नेयङ्मङ्स्थानावस्त्री इत्यनेन पुल्लिङ्गे एव निषेधः प्राप्तः। तत्र निषेधार्थं वर्तते वामी, तत्रैव लिखितं। तदत्र पुनः आदाय काचित् चिन्ता क्रियते। पश्यामः किमस्ति। ङितिः ह्रस्वश्च अप्राप्तविभाषा इयं। दृष्टमिदानीमेव अप्राप्तविभाषा कथं, किमर्थं च आदेयमिति। ह्रस्वयोः अप्राप्तौ इतरयोस्तु, इतरयोः दीर्घयोः, दीर्घयोस्तु नेजङ्मङ्स्थानोऽस्त्री इति निषेधे प्राप्ते आरम्भात्। तर्हि निषेधे प्राप्ते किं विकल्प्यते? निषेधस्य विकल्पश्चेदपि पक्षे विधिर्भवति, परन्तु निषेधज्ञानपूर्वकं पुनः विधिः कारणीयः इति लम्बायमाना प्रक्रिया इति विचिन्त्य विधिविकल्पे पर्यवसानं करोति। निषेधे प्राप्ते आरम्भात्। इह इयङ्मङ्स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ इति त्रीणि ईदूतोः विशेषणानि। एवं प्रथमवाक्यम् अस्माभिः तथैव कल्पितं। नित्यस्त्रीलिङ्गौ त्रिशब्दभिन्नौ इयङ्मङ्स्थानौ यौ ईदूतौ इत्येव खलु स्वीकृतं। तदत्र दर्शितं। ह्रस्वयोस्तु आख्याशब्दं विना, ह्रस्वयोर्विषये तु आख्याशब्दं विना केवलं स्त्रीवाचकत्वमेव आदाय अर्थः वर्णितः। अतः ह्रस्वयोस्तु स्त्रियाम् इत्येव एकमेव विशेषणम्। इयङ्मङ्स्थानत्वं वा नित्यस्त्रीत्वं तत् किमपि नास्ति, स्त्रियामिति केवलं। न तु नित्यस्त्रीत्वपर्यन्तम्। अत्र सर्वत्र कारणमस्ति। दीक्षितेन्द्रः साक्षात् सिद्धान्तं लिखति, अत्र शब्दरत्नकारः अत्र सर्वत्र कारणं दर्शयति अग्रे। अन्यथा इषु अशनि प्रभृतीनां, ह्रस्व उकारान्ताः ह्रस्व इकारान्ताः, इषु अशनि प्रभृतीनाम् उभयलिङ्गानां, केवल स्त्रीलिङ्गो नास्ति अयं, तर्हि उभयलिङ्गानां सर्वलिङ्गानाञ्च स्त्रीत्वेपि नदीत्वं न स्यात्। यदि नित्यस्त्रीलिङ्गशब्दस्यैव ह्रस्वविषये सम्बन्धः, तर्हि लिङ्गान्तर अभिधायकानाम् एतेषां किं न स्यात्? नदीसंज्ञा न स्यात् इति। कैयटरीत्या नित्यस्त्रीत्व अभावात्। वदन्तु इदानीं कैयटस्य किं मतं? लिङ्गान्तर अनभिधायकत्वं नित्यस्त्रीत्वम् इति कैयटस्य मतं। तर्हि भाष्यस्य किं वाक्यमुक्तम् इदानीं? स्त्रीविषयावेव यौ नित्यम् इत्यस्य कः अर्थः? यौ नित्यं स्त्रीविषयौ एव, अर्थात् स्त्रीभिन्नविषयौ न स्तः तौ इत्यर्थः लब्धः। अस्यैव वाक्यस्य सः अर्थः। तर्हि कैयटस्य मतं किमस्ति? लिङ्गान्तर अनभिधायकत्वं, तथा च यः नित्यं स्त्रीविषयः एव भवति इत्यस्य कः अर्थः? अस्त्रीविषयो न भवति। अस्त्रीविषयत्वाभावः इत्युक्ते लिङ्गान्तर अनभिधायकत्वम् इति कैयटस्य मतं लब्धम्। सम्यक् एतेन वाक्येन कैयटस्य मतम् अत्र लब्धम्। अनन्तरं हरदत्तमतेपि किं मतं तत्र? पदान्तरं विना स्त्रियां वर्तमानत्वम् इति कस्य मतं? हरदत्तस्य मतम्। अर्थात् अयं भिन्नभिन्नलिङ्गकः भवितुमर्हति, परन्तु अस्मात् शब्दात् स्त्रीत्वबोधः पदान्तरं विना सम्पद्यते चेत्, सम्प्रति पदान्तरं विना यदि अस्मात् शब्दात् स्त्रीत्वं प्रतिपद्यते तर्हि सः नित्यस्त्रीलिङ्गः इति व्यपदिश्यते। तर्हि अत्र हरदत्तमते
नित्यमेव यौ स्त्रीविषयौ इत्यन्वयः। नित्यमेव यौ स्त्रीविषयौ, नित्यमेव इत्यस्य पदान्तरं विना इत्यर्थः। नित्यमेव इत्यस्य सः व्याख्यानं कथं करोति? पदान्तरं विना इत्यर्थः। यदा यथा ह्यः अस्माभिर्दृष्टं सशङ्कचक्रो हरिः, हरिशब्दः सर्वथा बह्वर्थप्रतिपादकः इति कृत्वा इतरशब्दानाम् अभावे अयं विष्णुवाचकः इति प्रतीतौ क्लेशः। एवं खलु? परन्तु अस्य शब्दस्य, यस्य नदी संज्ञा विवक्षिता, तस्य शब्दस्य पदान्तरसापेक्षां विनापि यदि स्त्रीत्वप्रतिपादकत्वमस्ति तर्हि सः नित्यस्त्रीलिङ्गः इति कः अभिप्रेतवान्? हरदत्तः। अतः हरदत्तमतेऽपि ह्रस्वांशे नित्यग्रहणव्यावर्त्यालाभाच्च। एवं यदि अस्मिन् सूत्रे ह्रस्वविषये स्त्र्याख्यशब्दस्य सम्बन्धः कल्प्यते तर्हि सूत्रार्थः कः लब्धः? ह्रस्वांशे नित्यस्त्रीलिङ्गौ यौ इवर्णो वर्णौ तौ नदीसंज्ञौ वास्तः इति इत्यर्थः लब्धः। तर्हि नित्यस्त्रीलिङ्गौ इति सूत्रार्थे एव योजितं चेत् नित्यं यौ स्त्रीविषयावेव इति वाक्ये नित्यपदस्य का अपेक्षा पुनः? भाष्यस्य वाक्यं किमस्ति? स्त्रीविषयावेव यौ नित्यं। तत्र नित्यपदं पुनः किमर्थम् अपेक्षितम्? यदि भवन्तः अस्मिन् सूत्रे ह्रस्वविषयेऽपि स्त्र्याख्यपदं सम्बद्ध्य नित्यस्त्रीलिङ्गवाचकतामेव अभिप्रयन्ति तर्हि व्यावर्त्यं किमस्ति अस्मिन् वाक्ये नित्यपदयोजनेन? व्यावर्त्यं किमपि नास्ति। तर्हि व्यावर्त्यं नास्ति चेत् नित्यपदवैयर्थ्यप्रसङ्गः। अतः हरदत्तमतमाश्रित्य यदा नदीसंज्ञा साध्यते तत् कैयटमते तु नैव भवति इत्यन्यदेतत्। हरदत्तमते प्राप्तिरस्ति यस्य उभयलिङ्गत्वं, तत्र पुनः नित्यग्रहणवैयर्थ्यप्रसङ्गः। यत्र अपेक्षितं तत्र न भवति इति दोषस्तु अस्माभिरेतावता नोक्तः। विश्वशनिप्रभृतीनां नदीसंज्ञा न प्राप्नोति इत्ययं दोषस्तु अस्त्यैव। किञ्च भाष्ये वर्तमानस्य नित्यशब्दस्य अन्वयः एव न स्यात् इति द्वितीयः दोषः। नित्यग्रहणव्यावर्त्य अलाभाच्च अत एव आख्याग्रहणमपहाय स्त्रीशब्दमात्रं निष्कृष्य सम्बध्यते। आख्याग्रहणमपहाय स्त्रीशब्दमात्रं निष्कृष्य ह्रस्वविषये सम्बन्धः, अथवा स्त्र्याख्यशब्द एव सम्बध्यते तस्य केवलं स्त्रीवाचकत्वम् इत्यर्थः। नित्य इति शब्दः त्यक्तः। तदेतदाह ह्रस्वौ च इवर्णो वर्णौ स्त्रियामिति। ततः अग्रे कुत्र? सप्तम्येकवचने मतिशब्दे इदुभ्यामिति सूत्रमारब्धम्। कदाचित् चिन्तितं वा इदुभ्यामिति सूत्रं किमर्थम् अपेक्षितम्? किमर्थमपेक्षितम्? औत् इति एकं सूत्रमस्ति, अच्छघेः इत्यपि सूत्रमस्ति, इदुभ्याम् इत्यपि सूत्रमस्ति। त्रीणि सूत्राणि कृतानि भगवता। इदुभ्याम्, औत्, अच्छघेः। किमर्थमेवं त्रीणि सूत्राणि कृतानि? किं किम् एतेषां कार्याणि क्व भवन्ति? औत् इति सूत्र अस्तु, अच्छघेः इति तु अवगम्यते, हरिशब्दे गिसंज्ञकेषु प्रवर्तते, सम्यक्। इदुभ्याम् इति क्व प्रवर्तते? औत् इति क्व प्रवर्तते? नदीसंज्ञकेषु इदुभ्याम् इति प्रवर्तते वा? कथं भो इदुभ्याम् इत्यस्ति तत्र? ईदूद्भ्याम् इत्यस्ति वा? इदुभ्याम् इत्यस्य प्रवृत्तिः। सम्यक्। तर्हि मत्यादिशब्देषु ह्रस्व इकार उकारान्तेषु नदीसंज्ञकेषु ङेरां नद्यां नीभ्यः इत्येतद् बाधित्वा किं भवेत्?
औत्वार्थं किं सूत्रम् औत् इति तर्हि यत्र अपेक्षा नास्ति हा बाधकं तर्हि इदुभ्यामिति आं विधीयते हा तर्हि पश्यन्तु इदानीं भगवता त्रीणि सूत्राणि तु कृतानि आं विधीयते इदुभ्यां परस्य ङेरां स्यादिति वा ङेरां स्यात् तर्हि ङेरां नद्यां नीभ्यः इति किं करोति हा हा ओहो हा इदानीं वदन्तु तर्हि हा किं भोः किं वदति इदुभ्यां ङेरां स्यात् इदुभ्यां हा तर्हि क्रमः कः औत् इति सूत्रं क्व अस्ति इदुभ्यां तस्य अग्रे औत् वा हा अथवा औत् इत्यस्य अग्रे इदुभ्यां वा इदुभ्याम् इत्यस्य अग्रे औत् किं करोति औत् इदुभ्यां परस्य ङेः औत् स्यात् तर्हि नदीसंज्ञकाभ्याम् इति पदं नास्ति अत्र अस्ति वा नास्ति वा नास्ति इदुभ्यां परस्य ङेः औत् स्यात् क्व अस्ति कौमुद्यामिदं सखिशब्दे सख्यौ इति रूपसिद्धो वर्तते हा ततः अग्रे अच्चघेः एतस्य तु कार्यं प्रसिद्धं हरौ इत्यत्र वर्तते हा तर्हि इदानीं ङेरां नद्यां नीभ्यः इत्यनेन नदीसंज्ञकेषु सर्वत्र आं विहिता नदीसंज्ञकेषु सर्वत्रैव हि आं ङेरां नद्यां नीभ्यः इत्यनेनैव विहिता इदुभ्याम् इति सूत्रं किं करोति तर्हि एकयोगे कृते तु इदुभ्यां परस्य औत् स्यात् इत्यर्थः लभ्यते तथा च ह्रस्वेषु नदीसंज्ञायां सत्यामपि इदुत्वमस्ति इति कृत्वा इदुदन्तत्वसत्वात् औकारादेशः एव प्राप्तः एवं तस्मिन् प्राप्ते तद्बाधनार्थत्वेन किं क्रियते इदुभ्याम् इति पृथक् सूत्रं क्रियते पृथक् सूत्रे कृते औत्वं प्राप्तं वा इति पुनः न पृष्ठति पृथक् सूत्रं करणं किमर्थम् एकयोगे क्रियमाणे सम्भावितस्य दोषस्य परिमार्जनार्थं तथा च इदुभ्याम् इत्यनेन द्विः आं विधीयते नद्यन्तत्वेनैव आमि प्राप्ते विवरणोवर्णान्तस्य नदीसंज्ञकस्य द्विः आं विधानम् अग्रे प्राप्यमाणस्य औतः बाधनार्थम् एवं तर्हि औत् इति सूत्रं कुत्र कार्यं करोति तर्हि इति फलितं सूत्रार्थस्तु अयं नास्ति इदुभ्यां परस्य ङेरौत् स्यात् परन्तु फलितं क्व यत्र घिसंज्ञा च नास्ति नदीसंज्ञा च न भवति तत्र पतिशब्दे सखिशब्दे च किं करोति औत् इति सूत्रं कार्यं करोति अन्यद् लक्ष्यमस्ति वा औदित्यस्य अन्यत्तु लक्ष्यं नास्ति नास्ति न वर्तते यतोहि दीर्घ इकारान्ते औत् इति सूत्रं कार्यं कर्तुं न शक्नोति नदीसंज्ञा स्याद्वा न प्रवृत्तिं नारति ह्रस्वे घिसंज्ञया बाधात् अच्चघेः इति भविष्यति अवशिष्टं नदीसंज्ञा घिसंज्ञारहितं सखिपतिशब्दस्थानमेव तदेव अत्र लिखति यत्तु प्राच औत् इति सूत्रे यत्तु प्राचा औत् इति सूत्रे घिनदि संज्ञा वर्जिताभ्याम् इति व्याख्यातम् नासो अक्षरार्थः सूत्रार्थस्तु अयं नास्ति सूत्रार्थः कः इदुभ्यां परस्य ङेरौत् स्यात् नासो अक्षरार्थः किन्तु पूर्वोत्तरसूत्रद्वयलभ्यः इदुभ्याम् अच्चघेः इति सूत्रद्वयं योजयित्वा यदा दृश्यते महावाक्यार्थबोधः यः सम्पाद्यते उत्सर्गापवादानां योजयित्वा तदा एतद् लभ्यते औत् इति सूत्रस्य एतावानेव अर्थः इति एवञ्च इदुभ्याम् इति सूत्र अनुपन्यसनं प्राचः प्रामादिकमेव
कुत्र क्व इदुभ्यामिति सूत्रस्य कुत्र अपेक्षा प्रकृते मतिशब्दे मतिशब्दे इदुभ्यामित्येतस्य अनुपन्यसनं प्राचः प्रामादिकमेव अवश्यमत्र किं वक्तव्यम् इदुभ्यामिति सूत्रेणैव मत्यामिति रूपं साधनीयम् इत्याशयः अन्यथा परत्वात् औत् इत्यनेन बाधः प्राप्नोति किञ्चित् शब्दरत्नं पश्यामः आदिता यूस्त्र्याख्यो नदी ङिति ह्रस्वश्च ह्रस्वयोः अप्राप्ताविति अत एव यूस्त्र्याख्यौ इति सूत्रे ह्रस्वघटितवाक्ये नेति निवृत्तम् इत्युक्तं भाष्ये दीर्घस्य अप्राप्ते दीर्घस्य निषेधे प्राप्ते ह्रस्वस्य सर्वथा अप्राप्ते अयम् आरम्भः इति कृत्वा नेति निवृत्तं कुत्र नेगुमंस्थानावस्त्री इत्यतः नेति निवृत्तं प्रतिषेधे प्राप्ते इति भावतात्पर्यक तत्र किं दर्शयति इत्युक्ते अप्राप्तविभाषायां लाघवं दर्शयति अप्राप्तविभाषायां लाघवं कथमिति लिखति भावतात्पर्यकता लाघवानुरोधेन विभाषात्वमेव उचितम् इति भावः कुतः इति दर्शितं यदि प्रतिषेधो वक्तव्यः तर्हि पूर्वं प्राप्तिः दर्शनीया ततः निषेधः तस्य निषेधस्य विकल्पः इत्येवं दीर्घा प्रक्रिया ह्रस्वयोस्तु स्त्रियामित्येव इति इष्वादिषु अप्राप्तिमाशङ्क्य ङितिह्रस्वश्च इत्यत्र नित्यस्त्रीलिङ्गौ इत्येवं विधो नियमः नाश्रियते इति कैयटोक्तिः उपक्रमानुरोधात् ह्रस्वांशमात्रविषया यूस्त्र्याख्यौ इति सूत्रे अत्रत्य इयङुमङ्स्थानौ इत्यंशस्य निषेधपरतया भाष्ये व्याख्यानेन निषेधस्य प्राप्तिपूर्वकतया तत्र नित्यस्त्रीलिङ्गौ इत्यस्य आवश्यकत्वाच्च इति भावः किं पृच्छति कैयटः एतद्वाक्यं लिखितवान् किं लिखितवान् नित्यस्त्रीलिङ्गौ इत्येवं विधः नियमः नाश्रियते कस्मिन् सूत्रे लिखति ङितिह्रस्वश्च तर्हि नितिह्रस्वश्च इत्यत्र सर्वात्मना सर्वांशेन नित्यस्त्रीलिङ्गौ इत्येवं विधनियमः नाश्रियते इति यदि स्वीक्रियते तर्हि दीर्घविषयेपि किं स्यात् लिङ्गान्तरविधानसत्त्वेपि नदीसंज्ञा प्रवर्तेत एवं दोषः प्राप्तः तर्हि स्मात् तस्य वाक्यस्य ह्रस्वमात्रविषयकत्वम् इति व्याख्यानं कर्तव्यं दीर्घविषये दीर्घ ईकार ऊकारान्तेषु नित्यस्त्रीलिङ्गत्वाभावेपि नदीसंज्ञा प्रसज्यते इति दोषः अस्य वाक्यस्य सामान्यतया अन्वये इदानीं तु किं क्रियते ह्रस्वविषये एव अस्य वाक्यस्य सम्बन्धः इति स्वीक्रियते तत्र किं मानम् इति पृष्टे भाष्ये यूस्त्र्याख्यौ नदी इत्यतः अग्रे दीर्घस्य विषये निषेधस्य सम्बन्धः दर्शितः दीर्घस्य विषये निषेधस्य सम्बन्धः दर्शितः तर्हि निषेधस्य सम्बन्धः दीर्घस्य विषये दर्शितश्चेत् प्राप्तिर्द्रष्टव्या निषेधस्य सम्बन्धः दर्शितश्चेत् आदौ प्राप्तिर्दर्शनीया तर्हि किं कर्तृके प्राप्तिः यूस्त्र्याख्यो नदी इति सूत्रेण प्राप्तिर्वक्तव्या तस्मिन् सूत्रे स्त्रीशब्दस्य केवलस्त्र्यर्थकत्वं नास्ति नित्यस्त्रीलिङ्गार्थकत्वमस्ति तस्मात् निषेधे प्राप्ते इति व्याख्यानं कृतम् इत्यतः हेतोः निषेधश्च प्राप्तिपूर्वकः तत्प्राप्तिसन्दर्भे नित्यस्त्रीलिङ्गस्य ग्रहणमस्ति अतः अत्रापि ईकार ऊकार दीर्घयोर्विषये नित्यस्त्रीलिङ्गस्य सम्बन्धः वर्तते तर्हि कैयटस्य यद्वाक्यं तत् केवलं ह्रस्वविषयकं
न तु दीर्घविषयकम् इति व्याख्येयम्। प्रश्नः सः कैयटस्य एतद्वाक्यप्रामाण्येन उभयविषयेऽपि नित्यस्त्रीलिङ्गता नाश्रियते वा इति पृष्टे तथा न, भाष्यप्रामाण्यात् इदं वाक्यं केवलं ह्रस्वविषयकम् इति व्याख्यायते। तदाह अन्यथा कैयटरीत्या इति स्त्रीविषयावेव यौ नित्यम् इति भाष्यस्य भाष्यस्वारस्येन कैयटः किं वदति इति व्याख्यायमानम्। उभयोः तदेव वाक्यं प्रमाणम्, हरदत्तस्य कैयटस्य च। कथं व्याख्यातम्? लिङ्गान्तरविशिष्टार्थ अनविधायकत्वरूपस्य नित्यस्त्रीत्वस्य तेन उक्तेः इति भावः। स्त्रीविषयावेव यौ नित्यम् इति वाक्यस्य लिङ्गान्तर अनविधायकत्वम् इत्ययमर्थः उपलब्धः कैयटेन। परन्तु हरदत्तेन तु किं कृतं? पूर्वभाष्ये एवकारः भिन्नक्रमः इति स्वीकृतम्। भिन्नक्रमः इत्युक्ते अन्यत्र अन्वितः भवति। त्रयाणां नास्ति, द्वयोरेव। स्त्रीविषयावेव यौ नित्यम् इति एतद् वाक्यं दृष्ट्वा स्त्रीविषयौ एव एवकारः केन सह सम्बद्धः? स्त्रीविषयतया सह सम्बद्धः। तर्हि कः अर्थः लब्धः? अस्त्रीविषयत्वस्य अभावः लब्धः। एवम् अस्त्रीविषयत्वस्य अभावः अर्थात् अस्त्रीविषयत्व अभावः इत्युक्ते स्त्र्यर्थमात्रबोधकत्वं स्त्र्यर्थभिन्नार्थ अबोधकत्वम् इत्यस्य कः अर्थः? लिङ्गान्तरस्य अबोधकत्वम् इत्यर्थः। इत्ययं पक्षः कस्य? कैयटस्य। हरदत्तस्तु किं कृतवान्? नित्यशब्देन सह एवकारं योजितवान्। नित्यशब्देन सह एवकारः। तर्हि नित्यमेव यौ स्त्रीविषयौ, नित्यमेव यौ स्त्रीविषयौ। तर्हि नित्यमेव इति पदस्य सह व्याख्यां कां करोति? पदान्तरं विना यौ स्त्रीविषयौ इति करोति। पदान्तरं विना यौ स्त्रीविषयौ। यथा यस्य शब्दस्य एकार्थप्रतीतिः तस्य शब्दस्य कदा वा प्रयोगः क्रियतां सैव अर्थः प्रतीयते, तत्र पदान्तरस्य अपेक्षा न भवति। यस्य तु बह्वर्थकत्वं तत्र अर्थनिश्चयार्थं पदान्तरस्य अपेक्षा भवति। उदाहरणं दृष्टम् हरिशब्दे। अत्र तथा सः पश्यति, अयं शब्दः स्त्र्यर्थं बोधयितुं समर्थो वा? तर्हि सः नित्यस्त्रीलिङ्गः। सर्वदा समर्थो वा न वा इति न, सम्प्रति सः शब्दः पदान्तरस्य सहायं विना स्त्र्यर्थं बोधयितुं समर्थश्चेत् सः नित्यस्त्रीलिङ्गः इति सः व्याख्याति। अतः कथञ्चित् भवतु, सम्प्रति सः स्त्रियाम् अस्ति वा इत्येव। तथा नास्ति। कैयटमते सः यथावद् वाक्यं स्वीकृतवान्, स्त्रीविषयावेव, स्त्रीविषयतायामेव एवकारः अवधारितः। अनेन तु नित्यशब्देन सह एवकारः योजितः। पूर्वभाष्ये एवः पश्यतु, एतत् अनुकरणमस्ति। एव इत्यस्य प्रथमा एकवचनम्, एवः एवो इति जातम्। एवो इत्यस्य एवकारः इत्यर्थः। पूर्वभाष्ये एवः भिन्नक्रमः, नित्यमेव यौ स्त्रीविषयौ इत्यन्वयः। नित्यमेव इत्यस्य पदान्तरं विनापि इत्यर्थः इति वृत्त्याशयं व्याचष्टे। इष्वादीनाञ्च शब्दार्थं किं शब्दार्थः एव स्त्रीत्वम् इति तेषां पदान्तरं विनापि स्त्रियां वर्तमानत्वेन व्यावर्त्याभावः इति भावः। एवं खलु? इदानीम् इष्वादीनां कैयटमते इदानीमपि किं न भवति? नित्यस्त्रीत्वमिति स्वीकुर्मश्चेत् नदीसंज्ञा एव न भवति। नित्यस्त्रीत्वपदस्य स्वीकारे ह्रस्वविषये नित्यस्त्रीत्वं नास्ति तेषां। स्त्र्यर्थवाचकत्वमस्ति परन्तु नित्यस्त्रीत्वं नास्ति। अतः नदीसंज्ञा भवितुमेव नार्हति कैयटमते। हरदत्तमते भवितुमर्हति, परन्तु तथा सति नित्यग्रहणस्य औचित्यमेव नास्ति। स्त्रीविषयावेव यौ नित्यं पदान्तरं विना इत्यादि किमर्थं व्याख्येयं पुनः?
भवता तु नित्यस्त्रीलिङ्गो इत्येव खलु व्याख्यानं कृतमस्ति। अतः हरदत्तमते नित्यपदस्य वैयर्थ्यप्रसङ्गो भवति। तत्र तु अस्ति। कुत्र आख्याग्रहणस्य वा नापेक्षितमित्येव अस्माकं तु सैव आशयः। अनुवर्त्यते तेदेव खलु दोषः उच्यमानः। यैरुस्तु अनुवर्त्यते तेषाम् अयं क्लेशः इत्युच्यमानः। कैयटेन अनुवर्तितमित्यपि न, हरदत्तेन अनुवर्तितमित्यपि न। अनुवर्त्यते चेत् अयं दोषः। ततः अग्रे आख्याग्रहणम् अपहाय स्त्रीत्वार्थकम् अपहाय इत्यर्थः। अर्थात आख्याग्रहणं त्यक्त्वा इत्युक्ते स्त्रीशब्दमात्रस्य सम्बन्धः इत्यत्र तात्पर्यम् एकम्। स्त्र्याख्यशब्दः एव सम्बध्यते, नित्यस्त्रीत्वार्थं त्यक्त्वा अनुवर्तते, तमर्थं किं जहाति इत्यर्थः। स्त्रीशब्दमात्रमिति स्त्र्याख्यपदं स्त्रीबोधकौ इत्येतन्मात्रार्थकं निष्कृष्य पूर्वोक्तार्थम् अपहाय सम्बध्यते इत्यर्थः। इयं किं नागेशस्यैव आशयः। शेखरे अयमेव आशयः उल्लिखितः। स्त्रीशब्दमात्रं न अनुवर्तते, स्त्र्याख्यशब्दः एव अनुवर्तते, तस्य अयमर्थः इति वदति। पूर्वोक्तार्थे तात्पर्यं ग्रहणीयं। परत्वादिति ज्ञेरामपेक्षया इत्यर्थः। ज्ञेरां नद्यां निभ्या इत्यतपेक्षया औत् इत्यनेन औत्थं प्राप्तम् इति। अस्तु, ततः अग्रे अचिरऋतः प्रातः दृष्टमेव, तदग्रे अन्ये पाठयिष्यन्ति। तद्दृष्टमत्रापि कश्चन विशेषः एव विचारः अस्ति, यत्तु व्याचक्ष्युः इत्यादि विषयाः सन्ति। भवतु। इतः ऊर्ध्वं श्वः आरभ्य गणेश्वरनाथझावर्याः पाठयिष्यन्ति।